प्रीयते वा? आं महोदय। जनकेन समादिष्टाः दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिताः मार्गे ते अयोध्यां प्राविशन् पुरीम्। जनकेन समादिष्टाः, जनक महाराजेन आज्ञप्ताः दूताः ते दशरथस्य आनयनार्थे अत्र यत् प्रवृत्तं यदभवत् अत्र मिथिलानगरे तत् कथयितुं ते सर्वेपि आदिष्टाः जनकेन। ते बहुदूरं गतवन्तः। तेषां वाहनानि इत्युक्ते अश्वाः अतीव श्रमं प्राप्तानि वाहनानि। अश्वाः श्रमं प्राप्तवन्तः। त्रिरात्रम् उषिताः, मध्ये मार्गं ते गमनसमये रात्रित्रयम् उषितवन्तः। इत्युक्ते अतिवेगेन गच्छन्तः चेदपि दिनत्रयम् अभवत् इति तात्पर्यम्। दिनत्रयम् अभवत्। मार्गे ते अयोध्यां प्राविशन् पुरीम्। मिथिलानगरतः अयोध्यानगरी पर्यन्तं दिनत्रयं भवति। इदानीमपि तथैव भवति। अतः यदि वयं रथेन गच्छामः, अश्वैः गच्छामः तर्हि तथा एतेपि गतवन्तः। ते राजवचनात् गत्वा राजवेश्म प्रवेशिताः। राजवचनात् राजगृहपर्यन्तं गताः। तदनन्तरं वयं मिथिलानगरतः आगताः, महाराजस्य सेवकाः वयम् इति यदा उक्तवन्तः द्वारे, तदा प्रवेशिताः। आगच्छन्तु अन्तः इति प्रवेशः अभवत्। बद्धाञ्जलिपुटाः ददृशुर्देव संकाशं वृद्धं दशरथं नृपम्। तत्र इदं प्रथमतया दशरथं दृष्टवन्तः ते सेवकाः। तेषां नेत्रयोः देववत् भासते स्म दशरथः। वृद्धः, फलितश्मश्रुः दशरथः, अतः देववत् प्रकाशते। बद्धाञ्जलिपुटाः सर्वे दूताः विगतसाध्वसाः राजानं प्रश्रितं वाक्यम् अब्रुवन् मधुराक्षरम्। बद्धाञ्जलिपुटाः, अंजलिं बद्धवन्तः सर्वेपि दूताः विगतसाध्वसाः। साध्वसम् आतंकं, भयं, संदेहं सर्वमपि त्यक्तवन्तः। संतोषेण उक्तवन्तः, निर्भयम् उक्तवन्तः। यदभवत् तदुक्तवन्तः। अहं वक्तुं न शक्नोमि, भवान् वदतु, भवान् वदतु, भवान् वदतु, भवान् वदतु इति न उक्तवन्तः। सर्वेपि अहं वदामि, नारायणः वदति खलु अहं वदामि, श्रीकृतिर्वदति खलु अहं वदामि, तद्वत् सर्वेपि नारायणः वक्तुं शक्नोति, नरः वक्तुं शक्नोति, नारदः वक्तुं शक्नोति, वाल्मीकिः वक्तुं शक्नोति। अत्र ये सर्वे सन्ति ते सर्वेपि वक्तुं शक्नुवन्ति। अतः त्वं वद अहम् अद्य न वदामि, श्वः न वदामि इति न वदन्ति स्म। यतः कार्यं मुख्यं, वचनं मुख्यं। दोषः भवति वा इति भयं न कर्तव्यम्।
वचन समये धैर्यं कर्तव्यम्। अहं सिद्धः नास्मीति केनापि न वक्तव्यम्। यस्मिन् कस्मिन्नपि समये अहं वक्तुं शक्नोमि। निद्रायाम् उत्थापयतु, निद्रां करोतु प्रथमम्। वरुण वदतु। किं वदामि? किमपि वदतु वरुण। मम नाम वरुणः। नारायण वदतु। मम नाम नारायणः। नारायण वरुण इति वचनं न। इदानीं दशरथस्य कृते वक्तव्यं वाक्यं वदतु। दशरथः एकः महाराजः। सः धर्मज्ञः, सम्यक् परिपालयति, प्रजान् सम्यक् एतत् रक्षति। सन्दर्भरहितं भवति। दशरथस्य कृते वक्तव्यं। हे महाराज प्रभो राजा। मिथिलानगरे किम् अभवत् इति वक्तव्यम्। हे राज महाराज महाराज प्रभो राजा। राजन् अहं जनकस्य महाराजस्य जनकस्य अहं मन्त्री अस्मि। उत्तमं। तर्हि किमर्थम् आगतवान् भवान्? अहं अन्यः वदतु। नारायणः न वदतु। अहं भवतः पुत्रस्य शिवस्य धनुः एव भञ्जितवान्। अतः जनकस्य पुत्रीं सीतां रामाय दत्तुं सः जनकमहाराजः इच्छति। अतः भवान् अपि पर्याप्तम्। अनन्तरं स्नेहा वदतु। महोदय, अहं वदामि वा? अनन्तरं वदतु। स्नेहा निद्रायामस्ति। स्नेहा वदतु। यत्किञ्चित् वदतु। जनकमहाराज किमभवत् इति। जनकमहाराज नगरे किमभवत् इति वदतु। इदानीं वरुण वदतु किमभवत् इति। हे राजन्, भवतः पुत्रः शिवस्य धनुषः भङ्गं कृतवान्। सः पर्याप्तम्। अन्य इदानीं वदतु स्नेहा। अनन्तरं वदतु। धनुं भङ्गं कृतवान्। शिवधनुं भङ्गं कृतवान्। महाबलः दक्षा वदतु। अनन्तरं वदामि महोदय। हे अयोध्याधिप अहं मिथिलानगरस्य जनकमहाराजस्य अमात्यः। किमर्थम् अत्र अभवत्? इदानीम् अतिरिक्त अनन्तरकथां वदतु। रामः धनुर्भग्नं कृतवान्। रामः धनुर्भग्नं कृतवान्। अतः मम राजः जनकः तस्य पुत्रिकां रामं विवाहं करिष्यामि इति रामस्य कृते दातुम् इच्छति। अनन्तरं कोला वदतु। दातुम् इच्छामि। कोला निद्रातः उत्तिष्ठतु। वदतु। महोदय, अहं वदामि वा? अवश्यम् अहं विवाहं करिष्यामि।
इति रामः वदति। रामः वदति वा? धिक्, अहं विवाहं करिष्यामि इति रामः वदति वा? अखिलेश वदतु। बाणः भग्नं कृतवान् खलु रामः, तदेव रामः सीता कल्याणं भविष्यति इति अहं उच्यते। वदतु। अनन्तरं रसेश्वर वदतु। भवान् कृपया मिथिलानगरे आगच्छतु। विवाहं भवान् आगच्छतु इति वदतु, आह्वयतु। कोऽपि नाह्वयति। महाराज दशरथः, भवान् नगरः आगच्छतु। उत्तमं। रामगीता वदतु। नमो नमः गुरुवर्य, इदानीमेव आगतवती। मम जनकमहाराज उक्तवान् दशरथं भवन्तम् आह्वयति। आह्वयति। जनकमहाराजम् अतः शीघ्रम् आगन्तव्यम्। शीघ्रम् आगन्तव्यं। भावना वदतु। रामः धनुर्भङ्गं कृतवान्, अतः मम पुत्रिका सीतां रामं दातुम् इच्छामि इति वक्तुम् इच्छति जनकमहाराज। अतः दशरथ महाराजं आह्वानं कृतवान्। आह्वातुं वयम् आगताः। मया एवं घण्टापर्यन्तं चिन्तयित्वा ते सर्वेपि उक्तवन्तः, निर्भयम् उक्तवन्तः। बद्धाञ्जलिपुटाः सर्वे दूताः विगत साध्वसाः। तेषां साध्वसं भय वातावरणं सर्वमपि नष्टं। राजानं प्रश्रितं वाक्यम् अब्रुवन् मधुराक्षरं। मधुराक्षरं, मधुराणि अक्षराणि यत्र वाक्ये भवन्ति तद्वाक्यम् अब्रुवन्। राजानं प्रश्रितं, विनयवन्तं राजानं। राजापि जनकमहाराजः प्रेषितवान् वा युष्मान् इति विनयेन वर्तते। मैथिलो जनको राजा साग्निहोत्र पुरस्कृतः। अग्निहोत्र पुरस्कृतः जनकः महाराजः। यत्किञ्चित् नूतनं कार्यं कर्तव्यं तर्हि अग्निहोत्रं गृहीत्वा कार्यं कर्तव्यम्। अग्निसाक्षिकं कार्यं कर्तव्यम्। इदानीं विवाह कार्यं कर्तुम् इच्छति जनकः। अतः మా దగ్గర నుంచి తీసుకొస్తాం. మాలాలంకరిస్తాం. మాలలు వెళ్ళాలి, కావాలి. అక్కడికి వచ్చిన తర్వాత వీళ్ళిద్దరు మాట్లాడుకోవాలి. ఇంకా ప్రవర్తన చాలా ఉంది. వాళ్ళ కులాలు వీళ్ళ కులాలు చెప్పుకోవాలి. ఇవాళ అష్టమి, రేపు నవమి. विवाहार्थं भक्ताः अत्र शृण्वन्तः भक्ताः इदानीमेव विवाह व्यवस्थायाः कृते प्रयत्नं कुर्वन्तः सन्ति। जनके मैथिलो जनको राजा साग्निहोत्र पुरस्कृतः। यदा कदाचित् कार्यकरण समये सर्वेपि
अग्निहोत्र पुरस्सरं कार्याणि कुर्युः अग्निसाक्षिकमेव कार्याणि कुर्युः अतएव जनकमहाराजः अपि अग्निहोत्र पुरस्कृतः मैथिलः मिथिला नगर्याः ईशः जनकः मुहुर्मधुरया स्नेह संरक्तया गिरा अग्निं हस्ते धृत्वा अतीव स्नेहेन पूरितः कुशलं च अव्ययं चैव सोपाध्याय पुरोहितं तव कुशलम् अव्ययं पृच्छति जनकः सर्वं कुशलं वा इति अग्निहोत्रं धारयन् पृच्छति उपाध्यायेन सहितं पुरोहित सहितं भवन्तं जनकः कुशलं पृच्छति कुशलं च अव्ययं चैव सोपाध्याय पुरोहितं जनकः त्वां महाराज पृच्छते सपुरस्सरं भवत्सम्बन्धिनः जनाः ये सन्ति तेषां सर्वेषामपि कुशलं वा इति कुशलं प्रथमं पृच्छति पृष्ट्वा कुशलमव्यग्रं वैदेहो मिथिलाधिपः कौशिकानुमते वाक्यं भवन्तमिदमब्रवीत् सः विश्वामित्रः किमर्थमागतवान् विश्वामित्रः बहु कष्टं मम कृते कल्पितवान् इति दशरथः मनसि चिन्तयति स्म अतः इदानीं वदन्ति एते दूताः जनकः त्वां महाराज जनकः त्वां परिपृच्छति सपुरस्सरं भवत् बन्धुमित्र परिवार पुरस्सरं भवन्तं पृच्छति पृष्ट्वा कुशलमव्यग्रं वैदेहो मिथिलाधिपः कौशिकानुमते वाक्यं भवन्तमिदमब्रवीत् कौशिकस्य अनुमतिं स्वीकृत्य भवतः कृते एतद्वाक्यमुक्तवान् भवतः कृते वाक्यमुक्तवान् विश्वामित्रस्य अभिप्रायं स्वीकृत्य तस्य अनुमतिं स्वीकृत्य उक्तवान् पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का ममात्मजा मम पुत्री अस्ति एका सा सीता सा वीर्यशुल्का पराक्रम एव धनं दातव्यं कैरपि तथा चेत् पुत्रीं ददामि अहम् इति मम प्रतिज्ञा अस्ति इति जनकमहाराजः भवन्तमुक्तवान् राजानश्च कृतामर्षाः निर्वीर्याः विमुखीकृताः वीर्यं येषां नास्ति ते सर्वेपि मम कृते पुत्रिका दीयताम् इति पीडितवन्तः जनकमहाराजं किन्तु जनकमहाराजः निर्वीर्याः ये सन्ति तान् सर्वान् विमुखीकृतवान् निर्वीर्याः पराक्रमरहिताः सर्वेपि विमुखीकृताः न दातुं शक्यते इति तिरस्कृताः राजानश्च कृतामर्षाः बहु कोपं प्राप्तवन्तः राजानः तथापि सः तिरस्कृतवान् जनकमहाराजः सेयं मम सुता राजन् विश्वामित्र पुरस्कृतैः यदृच्छया आगतैः राजन् निर्जिता तव पुत्रकैः सा इयं मम सुता मम पुत्री विश्वामित्र पुरस्कृतैः यदृच्छया आगतैः तव पुत्रकैः यदृच्छया हठात् वयं न चिन्तितवन्तः भवत्पुत्राः आगताः इति बहुवचनं वदति अथवा आगामि भरतशत्रुघ्नयोः अपि अत्र कन्याद्वयम् अस्ति इति सूचनं कर्तुं सः बहुवचनं वदति पुत्रकैः तव पुत्रकैः निर्जिताः मम सुताः मम पुत्री सीता तव पुत्रकैः निर्जिता अथवा एक एव रामः पुत्रीं निर्जितं कृत्वा
गौरवेण तेलुगु रामः इति कृत्वा बहुवचनेन रामुल वारु सीतनु गेलिचारु इति बहुवचने उक्तवान्। एते सर्वेपि तेलुगु जनाः शृण्वन्ति इति कृत्वा पुत्रकैः इत्युक्ते पुत्रेण इत्येव अर्थः। यदृच्छया आगतेन तव पुत्रेण सीता मम सुता निर्जिता जिता प्राप्ता धनुर्भंगेन तच्च रत्नं धनुर्दिव्यं मध्ये भग्नं महात्मना महात्मना भवतः पुत्रेण धनुः पूरणार्थं यदा प्रयतितं तदानीं भग्नमभवत्। रामेण हि महाबाहो महत्यां जनसंसदि बहवः जनाः अत्र पश्यन्तः आसन् सहस्रशः जनाः। तस्य धनुषः आनयनार्थमेव 5सहस्रं जनाः आसन्। अतः ते सर्वेपि यदा पश्यन्तः आसन् तदानीमेव रामः एतत् कार्यं कृतवान्। अस्मै देया मया सीता वीर्यशुल्का महात्मने भवतः पुत्रः महात्मा तस्मै मम पुत्री अवश्यं दातव्या अस्ति। प्रतिज्ञां कर्तुमिच्छामि तदनुज्ञातुमर्हसि। प्रतिज्ञां कर्तुमिच्छामि कल्याणं परश्वः भविष्यति एल्लुंडि कल्याणं अवुतुंदि। प्रतिज्ञां कर्तुमिच्छामि तदनुज्ञातुमर्हसि। अतः तत् त्वम् अनुज्ञातुम् अर्हसि। अनुज्ञां ददातु। तव अनुज्ञां विना रामः विवाहं न करिष्यति। सोपाध्यायो महाराजा पुरोहित पुरस्कृतः शीघ्रमागच्छ भद्रं ते द्रष्टुमर्हसि राघवौ। उपाध्यायेन सह भवतः उपाध्यायाः भवतः ये गुरवः पुरोहिताः तान् सर्वान् गृहीत्वा भवान् आगच्छतु। परश्वः विवाहः भविष्यति। शीघ्रमागच्छ भद्रं ते द्रष्टुमर्हसि राघवौ। प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि। मम प्रतिज्ञा अस्ति वीर्यशुल्का मम पुत्री वीर्यवते दातव्या इति। अतः रामः लब्धः भवत्सुतः वीर्यवान्। भवान् अंगीकृत्य पुत्रस्य कृते सीतां दातुं निश्चिनोति तर्हि मम संकल्पः पूर्णः भवति अन्यथा न भवति। अतः भवान् अंगीकरोतु भोः इत्युक्तवान् जनक महाराजः इति दूताः उक्तवन्तः। प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि। पुत्रयोरुभयोरेव प्रीतिं त्वमुपलप्स्यसे। द्वयोः पुत्रयोरपि त्वं प्रीतिम् उपलप्स्यसे। त्वं प्रेम प्राप्स्यसि। पुत्रयोः अत्र यद्यपि द्वयोः इति सीतायाः विवाहः एव निश्चितः इत्युक्तवान्, उर्मिलायाः इति नास्ति। किन्तु पुत्रयोर्द्वयोः जनकमहाराजः किं वदति कथं वदति किमर्थं वदति इति सः स्वयं न जानाति। मुखाद् आगच्छन्ति वचनानि आगच्छन्ति। अतः पूर्वमेव व्यग्रतायां किमपि किमपि वदति जनकः। एवं विदेहाधिपतिः मधुरं वाक्यमब्रवीत्। एवं विदेहाधिपतिः मधुरं वचनम् उक्तवान्। विश्वामित्राभ्यनुज्ञातः शतानन्दमते स्थितः। शतानन्दस्यापि मते अस्ति, तस्यापि अनुमतिं स्वीकृतवान्। विश्वामित्रस्यापि मते अस्ति, विश्वामित्रस्य अनुज्ञामपि स्वीकृतवान्। दूतवाक्यं तु तच्छ्रुत्वा, तात्पर्यं तु ज्ञातं दशरथेन। दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः वसिष्ठं वामदेवं च मन्त्रिणश्चैवमब्रवीत्। कदा विवाहः इति दशरथस्य मनसि वर्तते एव। अतः
दशरथः सः सद्यः एव अंगीकृतवान् किन्तु वसिष्ठं वामदेवं च मन्त्रिणश्चैवम् अब्रवीत् तान् सर्वान् अपि आहूय उक्तवान् दृष्टवीर्यस्तु काकुत्स्थः लक्ष्मणेन गुप्तः कुशिकपुत्रेण कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा विदेहेषु असत्यसौ। हे वसिष्ठ महर्षे, हे वामदेव महर्षे, कुशिकपुत्रेण गुप्तः गुप्तः मम पुत्रः इति वदति। नाम प्रथमं दृष्टा सीता इति आञ्जनेयः यथा उक्तवान् तथा गुप्तः कुशिकपुत्रेण। अरे रे इदानीं मया वार्ता प्राप्ता, मम पुत्रः गुप्तः अस्ति, रक्षितः अस्ति कुशिकपुत्रेण विश्वामित्रेण रक्षितः अस्ति मम पुत्रः इति तेषामपि मनसि विकारम् अपनीतवान्। एवं स्वस्य मनस्यपि विकारम् अपनीय वदति दशरथः कौसल्यानन्दवर्धनः जातः इदानीं मम पुत्रः लक्ष्मणेन सह भ्रात्रा विदेहेषु असत्यसौ विदेहदेशे अस्ति जनकमहाराजस्य नगरे वर्तते इति वयम् इदानीमेव ज्ञातवन्तः। दृष्टवीर्यस्तु काकुत्स्थः जनकेन महात्मना संप्रदानं सुतायास्तु राघवे कर्तुमिच्छति। रामस्य पराक्रमं दृष्टवन्तः किल ते। अस्माकं काकुत्स्थः ककुत्स्थवंशोद्भवः रामः जनकेन महात्मना वीर्यं रामस्य वीर्यं दृष्टम्। अतः रामस्य पराक्रमं दृष्टवान् किल। अस्माकं रामः दृष्टवीर्यः जातः किल। जनकमहाराजः रामस्य पराक्रमं दृष्टवान् किल। संप्रदानं सुतायास्तु राघवे कर्तुम् इच्छति। सुतायाः पुत्र्याः संप्रदानं कर्तुम् इच्छति। सीतायाः दानं कर्तुं संप्रदानं सम्यक् शास्त्ररीत्या विवाहं कर्तुम् इच्छति। पराक्रमवान् मम पुत्रः इति। यदि वो रोचते वृत्तं जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः। यदि भवन्तः अंगीकुर्वन्ति भवताम् एतद् रोचते तर्हि भवद्भ्यः तर्हि जनकस्य वचनं श्रुत्वा भवन्तः वयं च मिलित्वा पुरीं जनकस्य पुरीं गच्छामहे। वयं गच्छामः इति वक्तव्यं वा गच्छामहे इति वक्तव्यं वा इति नालोचयति जनकमहाराजः। गच्छामहे इति वदति, गच्छामः इति वदति, गच्छामहे इति वदति। शीघ्रं गन्तव्यमिति तस्य मनसि वर्तते। शब्दविषये चिन्तां न करोति सः। शीघ्रं मा भूत् कालस्य पर्ययः। कालस्य पर्ययः विलम्बः मा भूत्। अयमेव कालः श्रेष्ठः इति उक्तवान्। मन्त्रिणो बाढमित्याहुः सह सर्वैर्महर्षिभिः। महर्षिभिः सर्वैरपि आलोच्य एते मन्त्रिणः वसिष्ठः वामदेवः एते मन्त्रिणः ऋषयश्च अन्यैः ऋषिभिः अन्यैः मन्त्रिभिः सह आलोच्य अस्तु शीघ्रं गच्छामः इति। भवान् विवाहः इति चिन्तयति खलु। अतः अयं समयः आपन्नः। इदानीं पुनः किमर्थं विलम्बः। गच्छतु दशरथ, वयमप्यागच्छामः इति उक्तवन्तः। सुप्रीतश्च अब्रवीत् राजा श्वो यात्रेति च मन्त्रिणः। मन्त्रिणस्तु सुप्रीतश्च अभवत् राजा दशरथः। सम्यक् सन्तोषं प्राप्तवान्। श्वः एव यात्रा। श्वः इत्युक्ते श्वः उषसि, श्वः प्रातरेव यात्रा इतः आरभ्यते। सर्वेपि सिद्धाः भवन्तु। मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः ऊचुः प्रमुदिताः सर्वे गुणैः सर्वैः समन्विताः। मन्त्रिणः सर्वेपि तत्र रात्रिं आगताः मन्त्रिणः ते सर्वेपि परमसत्कृताः। राजसत्कारं प्राप्तवन्तः। राजभवने उपवेशिताः। राजभवने निद्रां कृतवन्तः। सर्वेपि सन्तोषं प्राप्तवन्तः। सम्यगस्ति महाराजा भवतः आतिथ्यम् इति उक्तवन्तः।
ओम तत्सद इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकांडे अष्टषष्टितमः सर्गः। हरिः ओम। ततो रात्र्यां व्यतीतायां सोपाध्यायः स बान्धवः राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत्। अनन्तरं रात्रिः व्यतीता व्यतीता इत्युक्ते चतुर्वादनं वा त्रिवादनं वा अभवत्, निद्रा न लग्ना। उपाध्याय पुरस्कृतः बन्धु सहितः राजा दशरथः हृष्टः सुमन्त्रमिदमब्रवीत्। सुमन्त्रम् उक्तवान्। अद्य सर्वे धनाध्यक्षाः धनमादाय पुष्कलं व्रजन्त्वग्रे सुविहिताः नानारत्नसमन्विताः। अस्माकं कोशागारे यद् धनमस्ति तद्धनं सर्वमपि पुष्कलं यथेष्टं धनं वाहनेषु रथेषु स्थापयन्तु। ते प्रथमं गच्छेयुः। किं किं प्रथमं कर्तव्यम् इत्यादिकं सर्वमपि गृहीत्वा गच्छेयुः। प्रथमम् उपकरणम् आवश्यकम्, अतः धनम् आवश्यकम्, सुवर्णम् आवश्यकम्, तस्य उपयोगः क्रियताम्। एतदर्थमेव मया 60 वर्षेभ्यः रक्षितं। चतुरंगबलं चापि शीघ्रं निर्यातु सर्वशः। चतुरंगबलं सैन्यमपि शीघ्रं गच्छतु। ममाज्ञा समकालं च यानं युग्यम् अनुत्तमम्। मम आज्ञा समकालम्। इदानीम् आज्ञां करोमि वा? इदानीमेव। कुत्र अस्ति रथः? रथः प्रथमं सिद्धः क्रियताम्। अभवद्वा? रथः सिद्धः अभवद्वा? वचनकालमेव कर्तव्यम्। किं विलम्बः क्रियते? रथः सिद्धः क्रियताम्, अश्वः सिद्धः क्रियताम्, इतोपि किं सिद्धः क्रियतां वदन्तु। दशरथस्य मते स्थिताः माणिक्याः सुवर्णं रजतं तथा के तदपि सर्वे वदन्तु। स्वयं न कुर्वन्तु। किं किम् आवश्यकं विवाहस्य कृते? सुवर्णशाटिकाः, सुवर्ण चलवाण्यः, सुवर्ण सङ्गणकः, तस्य कीबोर्ड् भवति खलु। कीबोर्ड् सर्वं माणिक्याः भवन्ति कीबोर्ड् मध्ये। अपि सीतायाः कृते दातव्यं। वदतु स्नेहे, किं किं नेतव्यं? रक्षा वदतु शीघ्रं शीघ्रं। सुवर्ण अंगुष्ठः, सुवर्ण पुष्पाः, अपि सुवर्ण अंगुष्ठः न, सुवर्णं मल्लिपूलु, जाजिपूलु, वदतु। निद्रां न करोतु। अखिलेश वदतु, किं किम् आवश्यकं विवाहार्थं? वज्रवैडूर्यम् आवश्यकम्। एकम् अग्निहोत्रम् आवश्यकम्। एकम् अग्निहोत्रम् आवश्यकं महोदय। अग्निहोत्रमपि गृहीत्वा गच्छन्तु। धार्मिकः वरुणः। सम्यक्। आवश्यकः, जलम् आवश्यकं, भोजनम् आवश्यकं। दिनाः खलु, भोजनं जलम् अपि वस्त्राः एताः सर्वाः आवश्यकाः। अपि एकः पण्डितः आवश्यकः। रामगीता वदतु, किं किम् आवश्यकं? पुष्पम् आवश्यकं, पुष्पाणि आवश्यकानि। उत्तमम्। बोट्टु द नोटर ब्लैक। अक्षजः वदतु, किम् आवश्यकम्? अक्षजः अपि आगच्छति तत्र विवाहार्थं। किम् आवश्यकम्? महोदय, यः विवाहं करोति द्वौ कन्दुकानि, सुवर्ण कन्दुकानि बालकानां क्रीडनार्थं। पुष्पाणि, कंदकानि। बन्धुमित्रः पुष्पकन्दुकानि अवश्यम्। उत्तमम्। बन्धुमित्रः सुवर्णकन्दुकानि चेत् पीडा भवति भारेण। बन्धुमित्रः महोदय। अस्तु, मम आज्ञा समकालं। शीघ्रं गच्छन्तु गच्छन्तु शीघ्रं। यानं युग्यं नाम रथः। अनुत्तमं वसिष्ठो वामदेवश्च जाबालिरथ कश्यपः मार्कण्डेय
कौसल्यस्तु दीर्घायुः ऋषिः कात्यायनस्तथा एते द्विजाः प्रयान्त्वग्रे स्यन्दनं योजयस्व मे। एतान् प्रथमं प्रेषयतु। वसिष्ठं वामदेवं जाबालिं कश्यपं मार्कण्डेयं दीर्घायुषं कात्यायनं ऋषिमपि प्रेषयन्तु शीघ्रं। किमर्थमित्युक्ते एते गत्वा तत्र विवाहार्थं पूर्वव्यवस्थां कुर्वन्ति। एते द्विजाः प्रयान्त्वग्रे स्यन्दनं योजयस्व मे। मम कृते एकं रथं सिद्धं करोतु। यथा कालात्ययो न स्यात् दूता हि त्वरयन्ति माम्। एते दूताः मां त्वरयन्ति, शीघ्रयन्ति। वयं गच्छामः, चलन्तु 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 इति गृहे पत्नीः अपि उक्तवान् वा न वा सर्वान् अन्यांस्तु वदति। वचनाच्च नरेन्द्रस्य सेना च चतुरङ्गिणी राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतोऽन्वयात्। नरेन्द्रस्य वचनात् सेना चतुरङ्गिणी सेना गता राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतो अन्वयात्। सेना अपि तस्य दशरथस्य सेना राजा यदा गच्छति तस्य पृष्ठतः चतुरङ्गावती सेना अपि गतवती। गत्वा तत्र भार्याः नोक्ताः इति न चिन्तयन्तु, ताः अपि गताः। पत्नीं विना तत्र कार्यं कर्तुं किमपि न शक्यते। अतः कौसल्या, सुमित्रा, कैकेयी सर्वाः अपि गताः। अत्र नोक्ताः इति कृत्वा न गताः इति न चिन्तयन्तु। गत्वा चतुरहं मार्गं विदेहान् अभ्युपेयिवान्। परश्वः विवाहः इत्युक्ते एते चतुर्दिनानि गतवन्तः। चतुर्दिनेषु न गतवन्तः, एकदिने एव गतवन्तः। यतः परश्वः विवाहः इति कृत्वा राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतोऽन्वयात्। गत्वा चतुरहं मार्गं विदेहान् अभ्युपेयिवान्। चतुर्दिनानि एकस्मिन् दिने एव गतवान्। पश्यतु इदानीं गच्छन्तु गच्छन्तु इत्युक्तवान्, गतवान् एव, प्राप्तवान् एव। अतः एकदिने एव गतवान्। मुदितो जनको ततो राजानमासाद्य वृद्धं दशरथं नृपं। मुदितो जनको राजा प्रहर्षं परमं ययौ। मिथिलानगरं प्राप्तवन्तः, अद्यैव प्राप्तवन्तः, इदानीमेव प्राप्तवन्तः। वृद्धं दशरथं प्राप्तं दृष्ट्वा जनकः अतीव सन्तुष्टः अभवत्। प्रहर्षं परमं ययौ, बहु सन्तोषं प्राप्तवान्। उवाच वचनं श्रेष्ठः नरश्रेष्ठं मुदान्वितं। मुदा सन्तोषेण अन्वितं युक्तं नरश्रेष्ठं श्रेष्ठः जनकः एवं उवाच अवदत्। स्वागतं ते नरश्रेष्ठ दृष्ट्या प्राप्तोऽसि राघव। हे राघव, दशरथ, तव तुभ्यं स्वागतं करोम्यहम्। मम पूर्वपुण्यवशेन लब्धः भवान्। दिष्ट्या नाम दैवेन, दैवं नाम अदृष्टं। मम अदृष्टेन भवान् लब्धः। पुत्रयोरुभयोः प्रीतिं लप्स्यसे वीर्यनिर्जितां। वीर्यनिर्जितां पुत्रयोः प्रीतिं लप्स्यसे। पराक्रमेण उत्कृष्टत्वं प्राप्तवान् भवतः पुत्रः, अतः तद्वारा सन्तोषं प्राप्स्यसि शीघ्रमेव। दिष्ट्या प्राप्तो महातेजाः वसिष्ठो भगवान् ऋषिः। वसिष्ठमहर्षिरप्यागतः भवता सह। अतीव सन्तोषं वयं प्राप्नुमः। सह सर्वैर्द्विजश्रेष्ठैः देवैरिह शतक्रतुः। देवैः शतक्रतुः यथा इन्द्रः भवति देवैः सह, तथा द्विजैः पुरोहितैः ऋषिभिः देवैः सहितः इन्द्रैव भवानपि पुरोहितैः राजभिः बन्धुभिः सह सम्यक् वर्तते। अतीव आनन्दः अस्माकम् इति सर्वेषां परिचयं प्राप्तवन्तः। ते आगतानां परिचयं। दिष्ट्या मे निर्जिता विघ्नाः दिष्ट्या मे पूजितं कुलं। राघवैः सह सम्बन्धात् वीर्यश्रेष्ठैर्महाबलैः। अस्माकं राघवैः सह सम्बन्धः, जनकानाम् अस्माकं राघवैः रघुवंशोद्भवैः सह अस्माकं सम्बन्धः अभवत्। एतत्
अदृष्टमस्माकं विघ्नाः सर्वेपि अपगताः मम दैवं सर्वं सम्यक् पूजितम् अतः एवं जातम् स्वप्रभाते नरेन्द्रत्वं संवर्तयितुमर्हसि श्वः प्रातः त्वं समावर्तनं कारयितुमर्हसि समावर्तन कार्यं भवतः पुत्रस्य समावर्तन कार्यं न कर्तम् अतः श्वः प्रभाते नरेन्द्रत्वं संवर्तयितुमर्हसि पुत्रौ संवर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठ विवाहं ऋषिसत्तमैः अहं श्वः एव यज्ञस्य पूरणं करिष्यामि यज्ञस्य अन्ते कन्यादानं कर्तव्यं यज्ञस्य समाप्ति समये एव कन्यादानं भूदानं हिरण्यदानं सुवर्णदानम् इत्यादिकं सर्वमपि क्रियते तर्हि महत् फलम् इति वदन्ति अतः अहं यज्ञं संकल्पितवान् यज्ञं श्वः एव पूरयिष्यामि यज्ञकाले यज्ञान्ते विवाहं करिष्यामि तस्य तद्वचनं श्रुत्वा ऋषि परश्वः विवाहः तस्य तद्वचनं श्रुत्वा ऋषि मध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिं ततः वाक्यं सर्वमपि श्रुत्वा वाक्यविदां श्रेष्ठः सः दशरथः जनकमहाराजं प्रति उवाच अब्रवीत् प्रतिग्रहो दातृवशः श्रुतमेतत् मया पुरा भवदिष्टं दातृवशः प्रतिग्रहः दाता इच्छति चेत् प्रतिग्रहः भवति दाता न इच्छति तर्हि कथं वयं प्रतिग्रहं कुर्मः अतः भवन्तः ददति तर्हि ददामि इति भवन्तः उक्तवन्तः भवदधीनाः वयं कन्या दीयते तर्हि गृहीत्वा गच्छामः जनकमहाराज भवान् न ददाति तर्हि वयम् अत्रैव भोजनं कृत्वा गच्छामः इति परिहासेन उक्तवान् दशरथमहाराजः दशरथस्य हि परिहासभाषणं किञ्चित् ज्ञायते यथा वक्ष्यसि धर्मज्ञ तत् करिष्यामहे वयं त्वं यदा यथा वदिष्यसि तथा वयं करिष्यामः तद्धर्मिष्ठं यशस्यं च वचनं सत्यवादिनः श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः सोऽपि अतीव आश्चर्यं प्राप्तवान् ओ वृद्धस्यापि भाषणम् अतीव आनन्दकरं वर्तते सत्यवादी एषः कीर्तिकरं वाक्यम् उक्तवान् धर्मयुक्तं वाक्यम् उक्तवान् दानं मदधीनमस्ति इति उक्तवान् मया दीयते तर्हि एव किल तेषां शुभमिति अतः सम्यक् उक्तवान् इति बहु आश्चर्यं प्राप्तवान् ततः सर्वे मुनिगणाः परस्पर समागमे हर्षेण महता युक्ताः तां रात्रिम् अवसन् सुखम् तां रात्रिं नाम अद्य रात्रिं सर्वामपि भवतामपि रात्रिः खलु अतः तां रात्रिम् अत्रैव वयं रात्रिं यापयामः इति सर्वेपि सुखं स्वस्वस्थाने स्वस्वप्रकोष्ठे स्वस्वगृहे स्वस्वनिवासस्थाने स्वस्वमन्दिरे स्वस्वभवने सुखं स्थितवन्तः अथ रामो महातेजाः लक्ष्मणेन समं ययौ विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन् एतद्भाषणादि सर्वस्य भाषणादेः अनन्तरं विश्वामित्रस्य अनुज्ञया रामः लक्ष्मणश्च विश्वामित्रेण सहितौ रात्रौ दशरथ समीपं गतवन्तौ तावत्पर्यन्तं रामलक्ष्मणयोः दर्शनं न जातं ज्ञातं वा तत्सेवसाः राजा च राघवौ पुत्रौ निशाम्य परिहर्षितः उवास परमप्रीतः जनकेन अभिपूजितः विश्वामित्रः रामलक्ष्मणौ गृहीत्वा यदा आगतवान् तदा राजा दशरथः अतीव सन्तोषं प्राप्तवान् जनकमहाराजः अपि अतीव जनकेन पूजितः सः दशरथः अतीव सन्तुष्टिं प्राप्तवान् जनकोऽपि महातेजाः
धर्मेण तत्त्ववित् यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः अनन्तरं यज्ञे अवशिष्टाः क्रियाः याः सन्ति ताः सर्वाः तस्मिन्नेव दिने रात्रौ कथञ्चित् पूरयित्वा पुत्रीभ्यां सह नाम इतोपि पुत्री न प्रतिपादिता किन्तु मनसा एव सिद्धां कृतान् उर्मिलां सिद्धां कृतवान् जनकमहाराजः अन्ये न जानन्ति अतः सुताभ्यां कृता यज्ञस्य सुताभ्यां च कृत्वा रात्रिम् उवासः पुत्रीभ्यां सह पुत्र्या एकया सह न उभाभ्यां पुत्रीभ्यां सह यज्ञकार्याणि अपि शीघ्रं कर्तव्यानि वत्से इति उक्त्वा ताभ्यामपि किञ्चित् कार्याणि शीघ्रं कारितवान् रात्रिम् उवासः पुनः भवती कदा मम समीपे स्वपिति वा मम समीपे पुनः कदा तिष्ठति वा कष्टं खलु इदानीं दास्यामि श्वः परश्वः श्वः पुनः दातुं न शक्यते अतः अद्य मम समीपे एव स्वपितु इति पुत्रीं जनकः स्वीकृतवान् पुत्रीद्वयमपि तथा समीपे स्वापितवान् ओम तत्सदित्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 1970तमः सर्गः हरिः ओम् ततः प्रभाते जनकः कृतकर्मा महर्षिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितम् श्वः प्रभाते किं भविष्यतीति वयं चिन्तयिष्यामः परश्वस्तु विवाहः भविष्यति हरिः ओम् स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः वो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं स्वभरयुतो ब्राह्मणाः सन्तु क्षयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरतां शतं सर्वेऽत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा तयाति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्ते वृत्रनाथे समभवत्ते भवत्मङ्गलं यन्मङ्गलं सुपर्णस्य विनता कल्पयत् पुरामृतं प्रार्थयानस्य तत्ते भवत्मङ्गलम् अमृतोत्पादने दैत्यान् घनतो वज्रधरस्य तदितिर्मङ्गलं प्रादात् तत्ते भवत्मङ्गलम् त्रीन् विक्रमान् प्रक्रमतो विष्णुदं ते सहायदासीन् मङ्गलं रामदूते भवत्मङ्गलम् ऋषे सागरा द्वीपा वेदा लोकादिशस्यते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा मङ्गलं गोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय वेदान्तवेद्याय मेघश्यामलमूर्ते पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् महोदय मम एकः प्रश्नः अस्ति अयमेव मम पतिः मम गतिः मम लक्ष्यं मम शुभं मम भाग्यम् इति चिन्तयित्वा स्वीकुर्वन्ति भवत्याः अम्बा दृष्टवती अम्बायाः पेळ्ळिचूपुलु अभवन् वा अभवन् महोदय किन्तु माता मञ्चश पेळ्ळिचूपुलु कारितवती मम माता अहम् उक्तवान् भवत्याः कृते करोमि मम कृते नावश्यकमिति सा एव अस्तु इत्युक्तवती सा एव मास्तु इत्युक्तवती एवं ममापि कारितवती अतः पूर्वकाले नासन् स्वस्ति सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे पुनः प्राचीनकाल संप्रदायम् आनयामः अतः कोलायाः विवाहः पेळ्ळिचूपुलु रहिताः भवन्ति एवमेव आगामि काले एवं वयं पुनः संप्रदायं वरुणस्यापि विवाहः पूर्वमेव दर्शनं मास्तु
माता पितृभ्यां ये प्रथम श्लोकः अष्टषष्टितमे सर्गे प्रथम श्लोकः द्वितीय श्लोकः तृतीय श्लोकः चतुर्थः श्लोकः सप्तम श्लोकः अष्टम श्लोकः नवम श्लोकः दशम श्लोकः एकादश श्लोकः षोडश श्लोकः हाँ तथा न चतुर्दश श्लोकः षोडश श्लोकः सप्तदश श्लोकः अष्टादश नवदश अनन्तरं एकोनसप्ततितमे सर्गे प्रथम श्लोकः द्वितीय श्लोकः तृतीय श्लोकः पंचम श्लोकः सप्तम श्लोकः अष्टम श्लोकः नवम श्लोकः दशम श्लोकः द्वादश श्लोके द्वितीय भागः त्रयोदश श्लोकः चतुर्दश श्लोकः षोडश श्लोकः सप्तदश श्लोकः अष्टादश श्लोकः एकोनविंशः श्लोकः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् परस्पर विरोधिन्योरेक संश्रय दुर्लभं संगतं श्री सरस्वत्योर्भूतयेस्तु सदा सतां कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेतत् हरिः ओम्। धन्यवादः महोदय, पुनर्मिलामः।